नमो नमः। हिमसंस्कृतवार्तायां भवतां सर्वेषां हार्दं स्वागतम्। अहमस्मि कमलशर्मा। सर्वप्रथमं हिमसंस्कृतवार्तापरिवारपक्षतः आङ्ग्लनववर्षस्य हार्दिक्यः शुभकामनाः। सम्प्रति मुख्यवार्ताः श्रूयन्ताम्। क्वाड संघस्य 20 वर्षाणि पूर्णानि इति अवसरे क्वाड विदेशमन्त्रिणां संयुक्तवक्तव्ये डॉक्टर एस जयशंकरः उक्तवान् यत् भारत प्रशान्तक्षेत्रस्य स्थिरतायाः प्रगतेः समृद्धेः च कृते क्वाड महत्त्वपूर्णशक्तिरूपेण भारतेन सह तिष्ठति। प्रयागराज महाकुम्भस्य कृते रेलमन्त्रालयः 3,000 विशेषरेलयानानि चालयिष्यति। ध्यातव्यं वर्तते यत् उत्तरप्रदेशस्य प्रयागराजनगरे 13 जनवरीतः 26 फरवरीपर्यन्तं महाकुम्भस्य आयोजनं भविष्यति। हिमाचलप्रदेशस्य राजधानी शिमलानगरे नगरनिगमेन सार्वजनिकशौचालयेषु पुरुषाणां मूत्रशुल्कं 5 रूप्यकाणि ग्रहीतुं निर्णयः कृतः। सार्वजनिकशौचालयेषु पुरुषाणां मूत्रशुल्कं ग्रहीतुं निर्णयं कृत्वा बहु कोलाहलः अभवत्। अतः नगरपालिकायाः मेयरः सुरेन्द्रचौहानः उक्तवान् यत् नगरपालिका सार्वजनिकशौचालयानां कृते किमपि शुल्कं न गृह्णीयात्। हिमाचलप्रदेशस्य उच्चन्यायालयेन शास्त्रीशिक्षकपदानां कृते वी.एड् इत्यस्य आवश्यकता अवैधरूपेण घोषयित्वा शास्त्री उपाधिधारकाणां कृते महती श्रान्ति दत्ता। न्यायाधीशः अजय मोहन गोयलः शास्त्रीशिक्षकाणां कृते वी.एड् इत्यस्य याचिकाः निस्तारयन् अवदत् यत् समुचितप्रक्रियया विना भर्तिपदोन्नतिनियमयोः संशोधनं विना च सर्वकारः निर्णयं कर्तुं न शक्नोति। हिमाचलप्रदेशस्य मुख्यमन्त्री सुखविन्दर सिंह सुक्खू हर दिन सेहत इति अभियानस्य प्रारम्भम् अकरोत्। शिमलायाः ओक् ओवरतः अस्मिन् अवसरे सः उक्तवान् यत् इदम् अभियानं प्रदेशस्य जनेभ्यः स्वास्थ्यं प्रति जागरूकतावर्धनाय व्याधीनां च निराकरणाय महत्त्वपूर्णम् अस्ति। ऑनलाइन संस्कृतशिक्षणं जनसञ्चार मुखपटलसमूहे उत्तरप्रदेश संस्कृतसंस्थानस्य प्रशासनिक अधिकारी महोदयस्य संस्कृतज्ञः जगदानन्दझा इत्यस्य जन्मदिनावसरे आयोजितायां संस्कृतप्रश्नोत्तरी प्रतियोगितायां राजस्थानतः कुलदीप चौरसिया प्रथमस्थानं प्राप्तवान्। द्वितीयस्थाने हिमाचलप्रदेशात् पूनम शर्मा, तृतीयस्थाने च जम्मू काश्मीरतः विद्यासागरः वर्तते। प्रतियोगितायाः पुरस्कारप्रायोजिका उत्तरप्रदेशात् श्वेता गुप्ता, आयोजकश्च गुजराततः राष्ट्रीयसंस्कृतप्रचारकः जगदीश डाभी आसीत्। इति वार्ताः। अधिकविस्ताराय अस्माकम् अन्तर्जालपुटसङ्केतं himsanskrit.com इति पश्यन्तु। धन्यवादः। जयतु संस्कृतं, जयतु भारतम्।